ಶ್ರುತಿಸ್ಮೃತಿ ಪುರಾಣಾನಾಂ ಆಲಯಂ ಕರುಣಾಲಯಂ ನಮಾಮಿ ಭಗವತ್ಪಾದ ಶಂಕರಂ ಲೋಕಶಂಕರಂ. ಅಪಾರ ಕರುಣಾ ಸಿಂಧುಂ ಜ್ಞಾನದಂ ಶಾಂತರೂಪಿಣಂ ಶ್ರೀಚಂದ್ರಶೇಖರ ಗುರುಂ ಪ್ರಣಮಾಮಿ ಮುದಾನ್ವಹಂ. श्रीगुरुभ्यो नमः. हरिः ओम्. सद्योः जातो वृषभः कनेन प्रभृत्तुमावदन्धासस्तुतस्य साधोः पीव प्रतिकामं यथा तेन सा शिरः प्रथमम् सोम्यस्य यज्जायाथास्तदहारस्य कामेंशोः पीयूषामपि वो गिरिष्ठाम् तन्ते माता परियोषा जनित्रे महः पितुर्दम आसिञ्चदग्रे उपस्थाय मातरमन्नामैत्तदिग्ममापश्यदभिसोममूधाः वयन्न चरद्गृत्सो अन्यान् महानी चक्रे पुरुधः प्रातीकः उग्रस्तु राशालभिभूत्योजा यथा वशन्तन्वन् चक्र एषः त्वष्टारमिन्द्रो जनुषा विभूयामुष्या सोमामपि मच्चमूषो शृणम्भो वेम मघवानमिन्द्रामस्मिन् भरे नृतामम् वाजासातौ शृण्वन्तामुग्रमूतये समत्सुग्धन्तम् वृत्राणि सन्धिकन्धनानाम्. ॐ शान्तिः शान्तिः शान्तिः. हरिः ओम्.